त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रय मुक्षा गौत्रवयो दधुः त्वद्रेष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रय मुक्षा गौत्रवयो दधुः त्वद्रेष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रय मुक्षा गौत्रवयो दधुः त्वद्रेष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रय मुक्षा गौत्रवयो दधुः त्वद्रेष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रय मुक्षा गौत्रवयो दधुः त्वद्रेष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रय मुक्षा गौत्रवयो दधुः त्वद्रेष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रय मुक्षा गौत्रवयो दधुः त्वद्रेष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रय मुक्षा गौत्रवयो दधुः त्वद्रेष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रय मुक्षा गौत्रवयो दधुः त्वद्रेष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रय मुक्षा गौत्रवयो दधुः त्वद्रेष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रय मुक्षा गौत्रवयो दधुः त्वद्रेष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रय मुक्षा गौत्रवयो दधुः त्वद्रेष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रय मुक्षा गौत्रवयो दधुः त्वद्रेष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रय मुक्षा गौत्रवयो दधुः त्वद्रेष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी
इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ
त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ
त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागे पुष्टिवर्धनम्
द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ
त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम्
द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदापदायाः छन्द इन्द्रियमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ
त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदा पदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदा पदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदा पदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदा पदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदा पदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदा पदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदा पदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदा पदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदा पदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः। ॐ त्वष्टा तुर्यो अद्युत इन्द्रागी पुष्टिवर्धनम् द्विपदा पदायाः छन्द इन्द्रयमुक्षा गौत्रवयो दधुः त्वदृष्णमः ॐ विश्वकर्मणे नमः।